ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಓಂ ನಮಃ ಪಾಣಿನಿ ಕಾತ್ಯಾಯನ ಪತಂಜಲಿಭ್ಯಃ ಶಬ್ದ ವಿದ್ಯಾ ಸಂಪ್ರದಾಯ ಕರ್ತೃಭ್ಯಃ ಪರಮರ್ಷಿಭ್ಯೋ ಮಹದ್ಭ್ಯೋ ಗುರುಭ್ಯಃ. ಗತಪಾಠೆ ಅಸ್ಮಾಭಿಃ ತತ್ರ ವೈಯಾಕರಣ ಸಿದ್ಧಾಂತ ಲಘುಮಂಜೂಷಾಯಾಃ ವಿಷಯ ಕಿಂಚಿತ್ ದೃಷ್ಟಂ. ಅದ್ಯ ಮಂಗಲಪದ್ಯಂ ಕಿಂಚಿತ್ ಪಠಿತ್ವಾ ತಸ್ಯ ಸಾಮಾನ್ಯತಃ ಅರ್ಥಂ ಜ್ಞಾತ್ವಾ ಅನಂತರಂ ಗ್ರಂಥೆ ಪ್ರವೇಶಂ ಕುರ್ಮಃ. ತತ್ರ ಮಂಗಲಶ್ಲೋಕಃ ಅಯಮಸ್ತಿ. अस्माकं परंपरा एव तथा अस्ति, शिष्टाचार परंपरा. तत्र शिष्टाचार परंपरायां सर्वत्र ग्रन्थस्य आदौ मंगलं क्रियते. तत्र एकः स्मर्तव्यः अस्ति, मंगलाचरणं क्रियते इति उच्यते. मंगलम् आचर्यते, मंगलम् अनुष्ठीयते इति शब्दप्रयोगः साधुः. मंगल आचरणं क्रियते इति कुतः? मंगलम् आचर्यते मंगलम् अनुष्ठीयते इति अलम्. अतः मंगलाचरणं क्रियते इति क्वचित् शास्त्रे प्रयोगः दृश्यते, किन्तु तदपेक्षया क्रिया एका भवतु खलु, मंगलम् आचर्यते. अस्तु, अतः मंगलाचरणम् आचरणस्य करणम् आचरणं क्रियते इति मास्तु. अस्तु, इदानीं तु मंगलपद्यम् अस्ति. नागेश भट्ट विदुषा नत्वा साम्बं शिवं लघुः वैयाकरण सिद्धांत मंजूषैषा विरच्यते इति मंगलश्लोकः. मंगलम् इति नाम उच्यते. मंगलं नाम किं? येन पठितेन अस्माकं मंगलं भवति तत् मंगलम् इति उच्यते. तर्हि मंगलं कतिविधं भवति? कायिकं, वाचिकं, मानसिकम् इति त्रिविधं भवति मंगलम्. कायिकं नाम कायेन, कायो नाम देहः, नाम दण्ड नमस्कारः इति उच्यते, पंचांग नमस्कारः इति उच्यते. एतत् सर्वं कायिक मंगले प्रविशति. पुनः मानसिकम् इत्युक्ते मनसा स्मरति ग्रन्थकारः. अनन्तरं वचसा स्तौति, वचसा मंगलम् आचरति. अधुना नागेशभट्टः नागेशभट्ट विदुषा नत्वा इति वचसा विहितमस्ति. नत्वा अहं नमस्कारं करोमि इति तेन सूचितं. पुनश्च मनसा तो अस्ति एव. यदि मनसि शिवः नासीत् चेत् कथं शिवनमस्कारः अनेन वचसा अपि कर्तुं शक्यते? अतः अनेन वचसापि नमस्कारः कृतः, मनसापि नमस्कारः कृतः. कायेन कृतो न वा इति सन्देहः भवितुम् अर्हति, किन्तु न सन्देहः. कुतः अयं शिष्टः प्रतिदिनं भगवतः गुरोश्च नमस्कारम् अवश्यम् अर्पयति, ज्ञानी सः. अतः सोऽपि नमस्कारः अर्थतः सिद्धः, सः वक्तव्यः इति नास्ति. किञ्च नत्वा इति शब्दः अस्ति खलु. नत्वा इत्यत्र कः धातुरस्ति? नमो प्रह्वत्वे शब्दे च इति वयं वदामः. नम इत्यपि अस्ति, नमो इत्यपि अस्ति. तत्र प्रह्वत्वे शब्दे च इति अर्थद्वयं तस्य एकस्यैव धातोः उक्तम्. प्रह्वत्वे नाम प्रह्वीभावः इति. प्रह्वीभावः नाम इदानीं ज्येष्ठाः आगच्छन्ति चेत् अस्माकं मनसः प्रह्वीभवनं भवति, नाम संकोचेन वयं भवामः. तावत्पर्यन्तं वयं यथा अस्माकम् इष्टमस्ति तथा वयं भविष्यामः. किन्तु यथा ज्येष्ठाः गच्छन्ति किञ्चित् प्रह्वीभवनं भवति खलु, नाम किञ्चित् शिरसः नमनं भवति, किञ्चित् एवं हस्तयोः स्वीकारेण नमनं भवति. एतादृशं सर्वं प्रह्वीभवनम् इति शब्देन उच्यते. पुनः शब्दे च इति उक्तं. शब्दो नाम वचसा स्तुतिः इति अर्थः. एतदर्थद्वयं धातुनैव लभ्यते. प्रह्वीभवनं पुनश्च शब्दोच्चारणं नाम स्तुतिरूपकरणं. किन्तु कायिक नमस्कारः इति प्रह्वीभाव शब्दार्थः अपि इति स्वीकर्तुं शक्यते. अन्ततस्तु नमस्कारत्रयमपि नाम त्रिविध नमस्कारोऽपि एतेन आचरितः इति वक्तुं शक्यते. अस्तु, नागेशभट्ट विदुषा साम्बं शिवं नत्वा इत्यस्ति. साम्बं शिवं नत्वा अस्य कोऽर्थः? शिवः इत्युक्ते पार्वतीपतिः शिवः. साम्बम् इत्युक्ते अम्बा नाम माता इत्यर्थः. शिवस्य माता अस्ति वा?
शिवस्य तु माता नास्ति, किन्तु अम्बया सहितः शिवः साम्बः इति उच्यते। तर्हि अम्बा नाम का भवेत्? अम्बा नाम जगन्माता पार्वती इत्यर्थः। तर्हि शिवस्य माता नास्ति, किन्तु जगतः माता का अस्ति? पार्वती। अत एव अम्बा इति पार्वत्याम् उपयुज्यते शब्दः। अतः अम्बया सहितः साम्बः नाम शिवः पार्वती सहित शिवं नत्वा नमस्कारं कृत्वा इत्यर्थः। कैश्चिदेव मुक्तं तत्र अम्बा इत्युक्ते नागेशः स्वमातरं नमस्करोति। यतोहि अम्बायाः विषये अम्बा इत्येव वदति सः, मम पितुः पत्नी इति वा एवं न निर्दिशति खलु। मातरं सर्वदा माता अम्बा इत्येव निर्दिशति सर्वोऽपि। तथैव अम्बा नाम स्वमातरं। कुतः इत्युक्तौ शिवभट्टसुतो धीमान् सतीदेव्यास्तु गर्भजः इति ग्रन्थान्तरे स्वयं नागेशभट्टेन एवमुच्यते। अहं शिवभट्टसुतः, तर्हि अस्य पितुः नाम शिवः, मातुः नाम सती इति सतीदेवी। साक्षात् इदानीं परशिवः अस्ति, तस्य किं पत्नी अपि सती आसीत्, सतीदेवी, सा एव पार्वती जाता पुनः जन्मान्तरे। अस्तु, तर्हि एवं रीत्या अम्बा नाम अत्र का गृह्यते? अत्र सतीदेवी नाम माता गृह्यते, अथवा जगन्माता पार्वती स्वीकर्तुं शक्यते। अथवा इतोपि अन्यद् व्याख्यानमस्ति अस्य। इदं व्याख्याद्वयमस्ति, पार्वती शिवौ पुनश्च सतीदेवी शिवौ एवमासीत्। इतोपि नूतनं किञ्चित् व्याख्यानं, नागेशः स्वमातरं बाल्यकाले एव न दृष्टवान् सः, नाम दिवङ्गतः, बहोः कालात् पूर्वमेव दिवङ्गतः सः। कथं न दृष्टवान् इति आशङ्का भवति। यतोहि मातुः खलु पुत्र जन्म भवति, तर्हि न दृष्टवान् इति एतत् कथं? नाम तस्य ज्ञानं सम्यक् नासीत्। गर्भेण सः बहिः आगतः नागेशः, किन्तु बहु अल्पकालेनैव तस्य माता दिवङ्गता अस्ति। अतः न तस्य सम्यक् स्मरणं तस्य अस्ति। किन्तु पितामह्या तत्र पोषितः आसीदयं, पितामही पोषणं करोति स्म, कस्य? नागेशस्य। अतः शिवं साम्बं नाम अम्बा नाम स्वपितुः माता, साम्बं शिवं नाम अम्बा नाम माता। कस्य माता? स्वपितुः माता इति। अतः पितामह्या पोषितः अयं पितामहीं स्मरति, पितामह्याः नमस्कारं करोति इत्यपि प्रथा अस्ति। अस्तु, अन्ततः अत्र प्रकारत्रयेण अस्य विवरणं जातं। साम्बं शिवम् इत्यस्य प्रथमतः प्रकारः अस्ति शिवपार्वत्योः नमस्कारः। द्वितीयः प्रकारः अस्ति सतीदेवी शिवभट्टयोः नमस्कारः, मातापित्रोः नमस्कारः। तृतीयप्रकारः अस्ति पितुः नमस्कारः। अम्ब इति पदेन पितामही गृह्यते, कुतः? पोषणं तया कृतमिति। तर्हि मातुः त्यक्तं वा? मात्रा एव खलु अस्य जन्म जातम् इत्युक्तौ शिवम् इति तत्र पित्रा साकं मातुरपि स्मरणं तत्रैव जातमस्ति। पुनश्च अम्बा इति शब्देन तस्याः अपि ग्रहणं भवति इति कृत्वा सः एवं मनसि निधाय अत्र नागेशभट्टविदुषा नत्वा इति उक्तम्। किन्तु कदाचित् अस्माकं भ्रमः भवेत्, किम् अयम् अहङ्कारभरितो वा इति। कः? नागेशभट्टः। कुतः? नागेशभट्ट इति कथयति, विदुषा इति कथयति। किम् एकोऽपि कथयति वा तथा अहं विद्वान्, मम वाक्यं शृण्वन्तु इति कोऽपि कथयति वा? विनयभरितः सन् सर्वोऽपि वदति। अयं तु महद्ग्रन्थकर्ता, एवं कथं वदेत् इत्युक्ते श्रोतॄणां प्रवृत्त्यर्थमिति तत्र परिहारः उच्यते। इदानीं केनचित् विदुषा ग्रन्थः निर्मितश्चेत् अध्ययनार्थं सर्वेपि प्रवर्तन्ते। मन्देन यदि ग्रन्थः निर्मितश्चेत् कुतः प्रवर्तन्ते श्रोतृजनाः? मास्तु इति तत् त्यक्त्वा गच्छेयुः। अतः विदुषा इत्यपि तेनैव प्रयुक्तं। भट्ट इति कुतः प्रयुक्तं? भट्ट इति तस्य उपाधिः अस्ति। नागेश इति तस्य नाम, किन्तु भट्ट इति उपाधिः लब्धः अस्ति। अतः उपाधिः लब्धः इति सूचयितुं नाम सर्वेपि जनाः अत्र आदरं कुर्वन्तु इत्येतदर्थमेव अत्र नागेशभट्टविदुषा इति उक्तम्। अस्तु, अस्य ग्रन्थस्य नाम किं? वैयाकरण सिद्धान्त लघुमञ्जूषा इति। किन्तु श्लोके पश्यन्तु, वैयाकरण सिद्धान्त मञ्जूषा इत्यस्ति। लघुः कुत्र गतम् इत्युक्ते तत्रैव पूर्वत्र वाक्ये अस्ति।
कुत्र साम्बं शिवं लघुः इति लघुः इति तत्रैव पदं निक्षिप्तम् अतः लघुः वैयाकरणसिद्धान्तमञ्जूषा तर्हि लघुः इति यद् पदमस्ति खलु अस्य अर्थः लाघवं लघुत्वम् अस्य कुत्र अन्वयः लघुः वैयाकरणो वा लघुः सिद्धान्तो वा लघुः मञ्जूषा वा वैयाकरणां लघुत्वम् उक्तं चेत् नूनं ताडयेयुः नागेशस्य कुतः वैयाकरणाः प्रथमे हि विद्वांसो वैयाकरणाः इति सभायाम् इदानीं नैयायिकः मीमांसकः सर्वे उपविष्टाः भवन्ति तत्र प्रथम स्तरे के उपविशन्ति स्म प्रथमे हि विद्वांसो वैयाकरणाः इति किन्तु अन्ये हि कैश्चित् व्याख्यातं नैव प्रथमे हि विद्वांसो वैयाकरणः इति वक्तव्यं खलु विद्वांसो वैयाकरण इत्यत्र सन्धिरस्ति पूर्वरूपसन्धिः अस्ति पूर्वरूपसन्धिरस्ति चेत् कोऽर्थः विद्वांसो अनन्तरं यस् अल् स्थापनीयमस्ति प्रथमे हि विद्वांसो अवैयाकरणाः इति तैः व्याख्यातं तर्हि वैयाकरण भिन्नाः एव विद्वांसः न तु वैयाकरणः इति निषेधः कृतः किन्तु पुनः तत्र चर्चारब्धा अवैयाकरणः इति कथं समासः न वैयाकरणः अवैयाकरणः इत्यस्ति यथा अब्राह्मणम् आनय इति वयं वदामः तदानीं ब्राह्मण भिन्नम् आनय ब्राह्मण भिन्नम् आनय इत्युक्तौ किं लोष्टम् आनयति वा कश्चित् अथवा पुस्तकम् आनयति वा अब्राह्मणम् आनय इत्युक्तौ ब्राह्मण भिन्नं ब्राह्मण सदृशं च आनय इत्यर्थः एवमस्ति तर्हि ब्राह्मण भिन्नः कः क्षत्रियः सः ब्राह्मण सदृशः कथं सदृशः मनुष्यत्वेन सदृशः अतः ब्राह्मणः किं मनुष्यः क्षत्रियोऽपि मनुष्यः ब्राह्मण भिन्नः क्षत्रियः ब्राह्मण सदृशः क्षत्रियः तमानय कुतः यत्र नै प्रयुज्यते नयः प्रयोगः यत्र भवति तदानीम् अर्थद्वयं स्वीकार्यं तद् भिन्नं तत् सदृशम् इति अर्थद्वयं तर्हि इदानीं किं जातम् अवैयाकरणाः इति एतैरुक्तं खलु अन्यैः विद्वद्भिः वैयाकरण भिन्नाः वैयाकरण सदृशाः इति तर्हि वैयाकरण सदृशाः इत्युक्तौ अस्माकं भवता वर्णितं खलु नाम वैयाकरणानां कृते किमिति भवन्तो हि प्रथमे हि अविद्वांसः वैयाकरण प्रथमे हि विद्वांसो अवैयाकरणः इति आगतम् तर्हि विद्वांसो अवैयाकरण इति आगतं तर्हि वयं किं वैयाकरणाः अविद्वांसः इति भवतां तात्पर्यं खलु तर्हि अस्माकं सादृश्यमपि भवतः आगतं खलु कुतः अवैयाकरण इति छेदः कृतः अवैयाकरण इति शब्दस्य वैयाकरण सदृशः इत्यपि अर्थः ग्राह्य एव तर्हि अस्मदपेक्षया भवताम् उत्तमत्वं नागतम् अस्मत् सादृश्यमेव आगतं खलु यतोहि नयर्थः सादृश्यमपि इति पुनः वैयाकरणैः तत्र किञ्चित् पाण्डित्यं प्रदर्शितम् अस्तु एवमस्ति स्थितिः अत्र तु लघुः वैयाकरणः इति तत्र न अन्वयः कुतः एकं समस्तं पदमस्ति किम् अस्ति समस्तं पदं वैयाकरण सिद्धान्त मञ्जूषा इति समस्तं पदं समस्तं पदं यदा भवति तदानीं तस्य अर्थे एव अन्वयः कार्यः समस्तपदे एकैकमपि तत्र घटकं भवति तत्पदे तत्र अन्वयः न कार्यः यथा मुनित्रयं नमस्कृत्य इति सिद्धान्तकौमुद्याः श्लोकं वयं शृण्मः मुनित्रयं नमस्कृत्य इत्यत्र नमस्कृत्य नमस्कारः कृतः कस्य नमस्कारः कृतः मुनित्रयस्य कृतो वा मुनेः मुनीनां त्रयमिति तत्र विग्रहवाक्यम् उच्यते तर्हि मुनीनां नमस्कारो वा मुनीनां यत् त्रयं तस्य नमस्कारो वा इति प्रश्नः तदानीं सामान्यतः किम् उत्तरं दीयते मुनीनां खलु नमस्कारः क्रियते मुनीनां यत् त्रयं नाम किं तत् किं समूहात्मकं भवति समूहस्य कथं नमस्कारः समूहे प्रविष्टानां नमस्कारः व्यक्तीनां नमस्कारः व्यक्तिसमुदायस्य न नमस्कारः कदाचित् वयं वदामः भवतः न भवत् समुदायस्यैव नमस्कारः इति तथा तदन्यत् किन्तु अत्र मुनित्रयम् इत्युक्ते मुनिषु वस्तुतः अन्वयः कार्यः नमस्कारपदार्थस्य किन्तु सः समग्रः पदार्थः नास्ति पदार्थस्य एकदेशः मुनित्रयमिति एकमेव पदं तत्र शब्दद्वयं प्रविष्टं मुनि इति शब्दः त्रयमिति शब्दः तत्र प्रथमशब्दस्य यः अर्थः मुनिः तत्र यदि अन्वयः भवति चेत् तदानीं पदार्थ एकदेशे न अन्वयं प्राप्नोति सम्बन्धं न प्राप्नोति किन्तु पदार्थः समग्रे एव पदार्थे अन्वयं प्राप्नोति इति तत्र नियमः अस्ति तद्वदत्रापि
लघुः वैयाकरण इति वैयाकरणे अन्वयति कुतः सः पदार्थ एकदेशः पुनः सिद्धान्ते इति कुर्मः वैयाकरणानां सिद्धान्तः लघुः ये समीचीनं वा महान् अस्ति सिद्धान्तः इति तर्हि लघुः किमस्ति वैयाकरण इति न लघुः सिद्धान्तः इत्यपि न लघुः मञ्जूषा इति सम्यक् मञ्जूषा नाम पेटिका पेटिका कथमस्ति लघुः अस्ति इतः परम् अत्रापि प्रश्नः कृतः नाम वैयाकरणः यदि अस्ति चेत् सा नूनं प्रश्नं कुर्यात् तत्र कः प्रश्नः अस्ति अत्र लघुः मञ्जूषा इति अस्ति खलु इदं कथं मञ्जूषा इत्युक्ते स्त्रीलिङ्गशब्दः लघुः इति पुल्लिङ्गशब्दः खलु अतः लघुरयम् अतीव लघुरयम् इति वयं वदामः इत्युक्ते लघुः इत्यत्र विकल्पेन स्त्रीप्रत्ययः अत्र विहितः स्त्रीप्रत्ययपक्षे लघ्वी इति भवति तदभावपक्षे स्त्रियामेव लघुः इत्यपि भवति तत्र एकं सूत्रमस्ति ओतो गुणवचनात् इति सूत्रमस्ति तत्र वा उतः गुणवचनात् वा इति विकल्पः उक्तः इदं गुणवाची शब्दः अयं नाम लघु इति अयं शब्दः गुणवाची नाम लघुः नाम लघुत्वरूप गुणम् उक्त्वा किञ्चित् द्रव्यं वदति नाम लाघवं लघुत्वं कुत्र अस्ति ग्रन्थे अस्ति मञ्जूषायाम् अस्ति तर्हि गुणवाची अयं शब्दः गुणवाची शब्दः इति कृत्वा उतः वा उतः गुणवचनात् उतः इत्युक्ते उकारान्तः शब्दः लघु इति उकारान्तः शब्दः गुणं वदति च अतः विकल्पेन स्त्री प्रत्ययः इति अतः लघुः इति स्त्रियामपि अस्ति लघ्वी इत्यपि स्त्रियाम् अस्ति अत्रैव पाण्डित्यं प्रदर्शयति नाम आपाततः नागेशेन न असाधु प्रयुक्तः इति भाति लघुः मञ्जूषा वा कथमिति किन्तु तेन स्त्री प्रत्यय प्रकरणे तत्र आगमिष्यमाणं यत् सूत्रमस्ति ओतो गुणवचनात् इति तदाधारेण अत्र प्रस्तुतः नागेशेन अस्तु अनन्तरं विरच्यते इति अस्ति विरच्यते इत्यस्य तु मुनित्रयं नमस्कृत्य इत्यत्र यथा वयं शृण्मः खलु व्याख्यानं तथैव अस्ति एतत् सर्वं जातं मङ्गलश्लोकस्य सामान्यतः इदं व्याख्यानमस्ति इतः परमपि तत्र भट्ट इति शब्दस्य कोऽर्थः इति अत्र व्याख्यायाम् अस्ति अत्र लघु किं वैयाकरण सिद्धान्त लघुमञ्जूषायाः उपरि व्याख्याद्वयमस्ति एकं व्याख्यानं तत्र कुञ्जिका टीका इति अस्ति टीका इति अस्ति कुञ्जिका टीका इदानीं मञ्जूषायाः नाम पेटिकायाः उद्घाटनं केन भवति खलु तथा कुञ्जिकया एव कुर्वन्ति सर्वेपि तथा एतेन बहु किम् अहङ्कारेण नास्ति बहु उत्साहेन उक्तमस्ति मम कुञ्चिका अस्ति मम सविधे तां स्वीकृत्य लघुमञ्जूषायाः उद्घाटनं कृत्वा तत्र रत्नानि पश्यन्तु इति तथा धैर्यमस्ति अस्य अस्य टीकाकर्तुः नाम किं दुर्बलाचार्यः इति नाम दुर्बलाचार्यः इति किन्तु अत्यन्तं बलमस्ति शास्त्रे अस्य नामतः दुर्बलः किन्तु अर्थतः सबलः अयमस्ति दुर्बलाचार्यः अनेन कुञ्चिका टीका निर्मिता अस्ति तत्र दुर्बलाचार्यः बहु महान् विद्वान् आसीत् किन्तु कुञ्चिका टीका समग्रा नोपलभ्यते समग्रा टीका अस्माकं नोपलभ्यते वस्तुतः अथापि यदुपलब्धं तत् सम्यक् अस्ति तादृशी टीका इयं दुर्बलाचार्येण कृता टीका इतः परं बालं श्रूयन्ते खलु सर्वैः आं महोदय श्रूयते अस्तु सम्यक् श्रूयते अस्तु इतः परम् अन्या टीका अस्ति कला टीका इति अस्ति सा च टीका बालं भट्टेन निर्मिता बालं भट्टः इति नाम एते नामतः एवं सन्ति किन्तु कार्यतः बहु सम्यक् एते महात्मनः तत्र एकः क्षीरसागरभट्टः इति एकस्य नाम स्थापितं तस्य क्षीरसागरभट्टः तस्य नाम किन्तु गृहे क्षीरं पातुं नैव अवकाशः अस्ति तस्य तादृशः दुर्बलः दरिद्रः अतः वयं सर्वेपि इदानीं नाम स्थापयामः खलु अस्य इदं नाम अन्वर्थकं नाम न भवति व्याकरणशास्त्रे अन्वर्थका संज्ञा भवति खलु तद्वत् अत्र अन्वर्थकं नाम केषाञ्चिदेव भवति केषाञ्चित् रूढ्या नाम केवलं रूढिः तद्वत् इमे तथा न सन्ति इमे नाम वस्तुतः इमे रूढ्या एव प्रयुक्ताः अत्र शब्दाः यतोहि बालं भट्ट इत्युक्ते सः तत् बालः इति न वस्तुतः वामनाकारेण स्यात् अथवा बालं भट्ट इति प्रसिद्धिः अस्ति अस्तु पित्रा मात्रा च संकेतितं नाम अस्ति कला टीका कुञ्जिका टीका इति टीकाद्वयम् अस्ति
अत्र कलाटीकाकारः एकं श्लोकं लिखति स्वटीकायां। सः लिखति मंजूषास्थस्य मुक्तादेः न लाभः कलया विना वैयाकरण सिद्धांत ज्ञानस्यापि यथा तथा इति सा वदति। सा वदति एवं मम कलाटीकाम् अपठित्वा येन केनापि अत्र मंजूषायां विद्यमानस्य रत्नस्य प्राप्तिर्न भवति। तथाविधं धैर्यमस्ति एतेषाम्। एकः नाम्नि एव कुञ्चिकाटीका इति लिखति, अपरः कला इति वदति, किन्तु धैर्येण वदति मम कलाटीका साहाय्यं विना मंजूषायाः रत्नं न लभ्यते इति सः वदति। तथा धैर्येण वदति। नाम इयं टीका अवश्यं पठनीया, अन्यथा मंजूषा ग्रन्थस्य हार्दं नावगम्यते। आपाततः वाक्यस्य अर्थः अवगम्यते, किन्तु हार्दं नावगम्यते इति भावः। तर्हि अयं बालंभट्टः कः इत्युक्तौ अस्य तु समग्रा टीका लभ्यते मंजूषा ग्रन्थस्य उपरि। बालंभट्टः नागेशभट्टस्य शिष्यः प्रियः अतीव एकः अस्ति। सः कः? वैद्यनाथ पायगुण्डे इति अस्ति, बहु प्रसिद्धः। तेन शेखरादिग्रन्थानां व्याख्यानं कृतमस्ति वैद्यनाथ पायगुण्डे इति। नाम गुरुः स्वविद्यां सर्वामपि प्रायच्छत्। नागेशः स्वविद्यां सर्वामपि तस्य वैद्यनाथ पायगुण्डे महोदयस्य, तस्य पुत्रः अयं बालंभट्टः। वस्तुतः अनेनापि साक्षादेव श्रवणं जातं। नाम कस्य सविधे? नागेशभट्टस्य सविधे एव पुत्रेणापि अधीतं, पित्रापि अधीतं। नाम नागेशः सः किमस्ति, वर्षशतायुः इति वदन्ति नागेशस्य जीवितकालः। यतोहि सः मङ्गलाचरणं कृत्वा कृत्वा तत्र भगवतः प्रीतिर्जाता। अतः आयुष्मत् पुरुषकाणि भवन्ति च शास्त्राणि इतिवत् आयुष्यम् अतीव सम्यक् आसीत् अस्य। अत एव पुत्र पौत्र सर्वेपि एतेषां निकटे एव, नाम नागेशभट्टानां निकटे एव सर्वैः अधीतमस्ति। अस्तु, एतावत्पर्यन्तम् अस्माभिः सामान्यतः अत्र टीकाद्वयस्य परिचयः यः जातः। इतः परं साक्षात् एकं सिद्धान्तं पश्यामः अद्य। वस्तुतः अस्य सिद्धान्तस्य परिचयार्थं बहुपुटात्मकम् अपेक्षितम्, अथापि साररूपेण प्रथमः सिद्धान्तः कः वैयाकरणानाम् इत्युक्तौ वाक्यस्फोटसिद्धान्तः। स्फोटः इति अवश्यम् अस्माभिः ज्ञेयम्। नाम सर्वां सिद्धान्तकौमुदीम् अधीत्य पुनश्च वयं वैयाकरणाः इति तत्र भ्रमः मास्तु। नाम एतादृशं ज्ञानम् अपेक्षितमेव। सर्वम् अधीत्य यदि स्फोटविषये कश्चन वैयाकरणः, व्याकरणं यः सम्यक् अधीते, सः न जानाति चेत् स नूनम् अवैयाकरण एव। अपहास्यं कुर्वन्ति, अवश्यम् अपहासं कुर्वन्ति। यतोहि प्रमुखसिद्धान्तः तत्र वाक्यस्फोटसिद्धान्तः वैयाकरणानाम्। अत एव तत्र मूलवाक्येपि भवता द्रष्टुं शक्यते। तेन किमुक्तं? प्रथमपङ्क्तिरस्ति ग्रन्थे, तत्र वाक्यस्फोटः मुख्यः इति ग्रन्थकर्ता वदति। एकैकमपि पदमस्ति खलु नागेशस्य, बहु गाम्भीर्ययुतं तत्। तत्र अर्थाः बहवः भवन्ति। तत्र नाम कोऽर्थः? अनेकेषु वैयाकरणानां सिद्धान्तेषु वाक्यस्फोटः मुख्यः। तर्हि वाक्यस्फोटः मुख्यः अनेकेषु सिद्धान्तेषु। तर्हि अस्य विचारः इदानीम् अस्माभिः अवगम्यः अस्ति। प्रथमतः स्फोटः नाम कः, वाक्यं नाम किम् इति एतत् द्रष्टव्यम्। वाक्यं नाम अस्माकं ज्ञानं भवत्येव। वाक्यं नाम किम्? वाक्यं नाम पदानां समूहः वाक्यम् इत्युच्यते। तर्हि पदानां समूहः वाक्यं भवति। पदं नाम किम्? वैयाकरणः झटिति वदन्ति, पदं नाम सुप्तिङन्तं पदम् इति। वर्णाः पदं वाक्यम् इति एवं विभागः अस्माभिः क्रियते। तत्र वाक्य इति शब्दस्य व्युत्पत्तिः प्रदर्शनीया अस्ति। यतोहि प्रक्रियायामपि नैपुण्यं सम्पादनीयं खलु। वयम् आर्थिकग्रन्थे भवामः, तावत् आर्थिकग्रन्थे एव विरतिर्मास्तु, तत्र प्रक्रियायामपि सम्यक् निरूपणीयम् अस्ति। वाक्यं नाम तस्य विग्रहवाक्यं वक्तव्यं। वाक्यम् इति शब्दस्य उच्यते इति वाक्यम्। उच्यते इति वाक्यम्। उच्यते नाम प्रयुज्यते इत्यर्थः।
उच्चार्यते इति उच्यते खलु तदेव उच्यते इति वाक्यम् एतत् बहु मुख्यं यतोहि वयं वाक्यप्रयोगं सर्वत्र कुर्मः इदं वाक्यं साधु इदं वाक्यम् असाधु इति विचारयामः वाक्यम् इत्यस्य साधुत्वमस्ति न वा वाक्यमिति शब्दः कथं निष्पन्नः इत्यपि द्रष्टव्यम् यतोहि वाक्यस्फोटः इति खलु सिद्धान्तः प्रथमतः तत्र वाक्यम् इत्यत्र कः धातुरस्ति कः प्रत्ययः अस्ति इति द्रष्टव्यम् वाक्यम् इत्यत्र वच परिभाषणे इति तत्र परिभाषणे अर्थे वच धातुरस्ति वच परिभाषणे तत्र कः प्रत्ययः अस्ति वाक्य इत्युक्ते संशयः भवति य इत्युक्ते यत् प्रत्ययो वा ण्यत् प्रत्ययो वा इति संशयः भवति यतोहि भव्यं गव्यं नाव्यं यत् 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 इति यत्र यकारः अन्ते श्रूयते खलु सर्वत्र अयं यत् इति वा ण्यत् इति वा कथं निर्धारः इत्युक्तौ तत्र हलन्तः यदि अस्ति चेत् धातुः वच परिभाषणे इति वयम् उक्तं वस्तुतः वच इत्यत्र अकारः इत्संज्ञकः लुप्यते अवशिष्टं स्वरूपं वच इति तर्हि हलन्तः इति अर्थः यदि धातुः हलन्तः तस्मात् यदि यकारः अन्ते श्रूयते तर्हि सः ण्यत् प्रत्ययः भवति न तु यत् प्रत्ययः अत एव ऋहलोः ण्यत् इति सूत्रम् ऋहलोर्ण्यत् इति सूत्रम् तत्र ऋ हलोः इत्यस्ति खलु तर्हि हलन्तात् यत् प्रत्ययः क्रियते अतः वाक्यम् इति निष्पद्यते तत्र बहु स्वारस्यमस्ति अस्मिन् विषये नाम एतत् सर्वं प्रथमतः बुद्धौ निधाप्य अग्रे ग्रन्थपङ्क्तिः पठनीया अस्ति तथा अस्ति वाक्यम् इत्यत्र तर्हि धातुः अवगतः प्रत्ययः कः इति अवगतः यदा वच अनन्तरं ण्यत् इति अस्ति खलु ण्यत् इत्यत्र अवशिष्टं किं य इति अवशिष्टं तत्र यद् अन्यत् सर्वम् इत्संज्ञया तत्सर्वं गच्छति तदस्माकं सिद्धान्तकौमुदी पठनेनैव ज्ञायते इति कृत्वा अहं त्यजामि वच य इति अस्ति पुनः वृद्धिः भविष्यति अत्र वाच य इति भविष्यति कुतः नित् प्रत्ययः भवति खलु नाम यस्मिन् प्रत्यये नकारः इत् भवति तदानीं वृद्धिः कार्या भवति अत्र ण्यत् प्रत्ययः आगतः ण्यत् इत्यत्र नकारस्य इत्संज्ञायां लोपः अतः तत्र वृद्धिः भविष्यति वृद्धौ सत्यां नाम उपधावृत्तिर्भविष्यति तत्र वच इत्येतत् वाच् इति भविष्यति तर्हि वाच य किं भविष्यति वाच्य इति भविष्यति वाच्यः कः भवति अर्थः वाच्यः भवति इदानीम् अस्माकं वाक्यम् इति अपेक्षितं न तु वाच्यं तर्हि चकारस्य ककारः यदि क्रियते तर्हि वाक्यं सम्पद्यते तदर्थमेकं सूत्रमस्ति प्रसिद्धं चजोः कुघिण्यतोः इति सूत्रमस्ति तेन सूत्रेण निति प्रत्यये परे तत्र कुत्वं विहितं तदानीं वाक्यं चकारस्य ककारः जायते वाक्यम् इति निष्पद्यते एतद् अवश्यम् अस्माभिः ज्ञेयं यतोहि सर्वत्र वयं वाक्यं वाक्यम् इति वदामः एतद् वाक्यं तर्हि वाक्यम् इति शब्दस्य कोऽर्थः उच्यते यत् तत् वाक्यम् इति आगतम् अस्माभिः किम् उच्यते इदानीं मया पाठः क्रियते पाठकाले मया शब्दाः उच्चार्यन्ते एवं खलु मया शब्दः उच्चार्यते तर्हि कः उच्चार्यते शब्दः तर्हि उच्चार्यते यत् तत् वाक्यम् तर्हि मया शब्दः उच्चार्यते अतः शब्दः वाक्यं भवति शब्दः वाक्यम् इति अहं कथयामि भवन्तः सर्वे अङ्गीकुर्वन्ति वा झटिति आक्षेपं कुर्वन्ति महोदय शब्दः वाक्यम् इति कथं शब्दानां समूहः वाक्यं भवति खलु इति प्रश्नः अवश्यं भवति तदर्थं किमस्ति भोः वाक्यं तु शब्दः खलु अस्तु शब्दानां समूहः वाक्यं भवेत् किन्तु वाक्यं तु शब्दः खलु अवश्यं यदि वाक्यं शब्दः तर्हि साधु खलु इतरे शब्दाः अवश्यं भवन्ति चिन्ता नास्ति इदानीं वर्णः शब्दः पदं शब्दः वाक्यं शब्दः त्रयमपि शब्दः इति उच्यते तर्हि शब्दं कुरु मा शब्दं कार्षिः इत्यस्य कोऽर्थः मा शब्दं कार्षिः इत्यस्य अयमेव अर्थः वर्णं नाम वर्णस्य श्रवणं यथा न स्यात् पदस्य श्रवणं यथा न स्यात् वाक्यस्य श्रवणं यथा न स्यात् तथा कुरु इति वयं गृह्णीमः खलु किन्तु अयमस्ति नूतनः सिद्धान्तः वैयाकरणानाम् अस्माकं एतत् सर्वं सिद्धान्तकौमुद्यां न लभ्यते अत एव मञ्जूषायाः स्वारस्यमस्ति अयं ग्रन्थः अवश्यं पठनीयः वैयाकरणे अन्यथा न लभ्यते पुनः सिद्धान्तस्य
किं तत्त्वं यदस्ति खलु तस्य पुनः नैव लभ्यते नाम सम्यक् ज्ञानम् अस्तु वाक्यम् इत्युक्ते शब्दः इति मया उक्तं खलु वस्तुतः शब्दः इत्युक्ते वैयाकरणमते वाक्यमेव शब्दः नान्यः शब्दः इदं किञ्चित् सन्दिग्धं भवति सन्देहो भवति किं वर्णः अस्माभिः प्रयुज्यते खलु घटः घकारः अकारः टकारः अकारः घटः पुनः घटम् आनय शब्दान् प्रयुञ्ज्महे घटः इति एकः शब्दः आनय इति शब्दः किन्तु वैयाकरणमते वर्णाः न सन्ति किञ्च पदं नास्ति पदानि न सन्ति एकमेव अस्ति तत् वाक्यम् झटिति अस्माकं किमस्ति सर्वम् अध्ययनं व्यर्थमिव भाति वैयाकरणानां कुतः प्रकृतिः प्रत्ययः एतत् सर्वं किमपि नास्ति एषः वैयाकरणसिद्धान्तः अत एव अन्ते अधीयते आदावेव वदामश्चेत् सर्वेपि त्यजन्ति मास्तु इति तथा नास्ति अतः किमस्ति वाक्यं मुख्यं यतोहि इदानीम् अर्थ अवगमनं केन भवति मया उक्तं जलम् इति मया उच्यते जलम् इत्युक्ते किं चिन्तयन्ति भवन्तः किं पातुम् अपेक्षितं वा आनयने किं कार्यं मया यतोहि आकाङ्क्षा न शाम्यति तर्हि घटं जलम् इत्युक्ते अवश्यं कृत्यन्ते जलम् एकवारम् उक्तं जलम् इति पुनः उक्तं श्रोता किं चिन्तयति किं भोः इति अनन्तरं कुपितः गच्छति सः नैव किमपि न करोति अतः द्वारम् इत्युक्ते किं कुर्वन्ति पश्यन्ति द्वारम् पिधेहि इति वक्तव्यमिति नास्ति यदि अपेक्षितं चेत् सः अवश्यं पिधानं कृत्वा गच्छति तर्हि सर्वत्र वाक्येनैव अर्थबोधः भवति न तु शब्देन न वा वर्णेन अतः लोके किं प्रयुज्यते वाक्यमेव प्रयुज्यते अतः अर्थबोधनाय यत् उच्यते तदेव वाक्यं स एव शब्दः नान्यः नैव इदानीं द्वारमिति उक्तम् अर्थः ज्ञातः खलु द्वारमिति शब्दः उक्तः वाक्यम् उक्तं वा नैव वाक्यम् उक्तम् अथापि पिधेहि इति स्वयं बुद्ध्वा सः गच्छति खलु इत्युक्तौ तर्हि बुद्ध्वा गच्छति इत्युक्तौ पिधेहि द्वारमिति मत्वा एव गच्छति इत्यर्थः तर्हि तदपि वाक्यं खलु द्वारं पिधेहि इति द्वयं मिलित्वा वाक्यं भवति साक्षात् न वदेत् किन्तु मिलित्वा सः अर्थज्ञानम् अवश्यं प्राप्नोति अस्तु वाक्यम् इति शब्दस्य अन्ततः कोऽर्थः साररूपेण वक्तव्यश्चेत् उच्यते अर्थबोधनाय परं प्रति यत् तत् वाक्यम् इति आगतं शब्दः इत्यर्थः तर्हि वाच्यः इति अस्ति खलु अन्यः वाक्यं वाच्यं वाच्यः नाम अर्थः वाक्यं नाम शब्दः वाच्यं नाम अर्थः इदानीं कस्यचित् नाम अस्ति रामचन्द्रः रामः इति नाम अस्ति रामः इति शब्देन कः अवगम्यते अस्तु अयोध्याधिपतिः श्रीरामचन्द्रः अस्तु सः अवगम्यते तर्हि राम इति शब्दः वाक्यम् इत्युच्यते रामः इति शब्दः वाक्यम् इत्युच्यते अस्माभिः कथं रामः इति कथं वाक्यं भवितुमर्हति इति वयं चिन्तयामः अहं निरूपयामि कथं वाक्यम् इत्युक्तौ रामः इत्यत्र कति शब्दाः सन्ति इति चिन्तनीयम् रामः सर्वेपि वदन्ति रामः इत्यत्र द्वयं राम अनन्तरं सुप्रत्ययः योजनेन रामः विसर्गः क्रियते रामः भवति किन्तु अहं वदामि तत्र रमधातुरस्ति रामः इत्यत्र घै प्रत्ययः अस्ति अनन्तरं सुप्रत्ययः अस्ति तर्हि एकः शब्दः द्वौ वा त्रयो वा त्रयः शब्दाः सन्ति रामः इति शब्दे तर्हि शब्दानां समूहः आगतः तर्हि रामः इति पदं वा वाक्यं वा वाक्यम् इति वक्तव्यं झटिति वैयाकरणानां नैव राम इत्युक्ते एतत् न पदं रामः इत्युक्ते एव पदं कुतः सुप् तिगन्तं पदं सुबन्तं नाम सुप्रत्ययः यस्य शब्दस्य अन्ते वर्तते तदेव पदं न तु अन्यत् पदं तर्हि राम इत्यत्र कति शब्दाः सन्ति राम इत्यत्र रमधातुः घै प्रत्ययः सुप्रत्ययः त्यक्तः न योजितः इदानीं शब्दद्वयम् आगतं तर्हि शब्दसमूहः द्वयोः शब्दयोः मेलनं भवति चेत् तद्वाक्यं भवितुमर्हति वा नार्हति वस्तुतः वैयाकरणमते किन्तु शब्दसमूहः वाक्यं खलु सर्वेपि जानन्ति नैव अतः एव वैयाकरणे किमुक्तं
पदसमूहः वाक्यं न तु शब्दसमूहः। बहु व्यत्यासः अस्ति। वयं चिन्तयामः किं रामः राम जलमानय इति मया उक्तम्, अथवा राम माम् अनुगृह्ण इति एवमेवम् उच्यते खलु, अनुगृह्णीष्व इति एवं पदानि प्रयुज्यन्ते। तत्र पदान्यपि सन्ति, शब्दाः अपि सन्ति, किन्तु शब्दसमूहः अन्यः, पदसमूहः अन्यः। आपाततः वयम् एकार्थे एव प्रयोगं किं कुर्मः, किमिति शब्दसमूहः पदसमूहः इत्युक्ते एक एव इति, किन्तु भिद्यते। तर्हि वाक्यम् इत्यस्य शब्दः इति अर्थो अवगतः। वाच्यम् इत्युक्ते किं, राम इति वाक्यं, राम इति शब्देन यः पदार्थः अधिगतः रामः श्रीरामचन्द्रः सः वाच्यः भवति। इदानीम् अस्माकं सर्वेषां नाम भवति, मम नाम कृष्णः, कृष्णेन वाच्यः अहं, कृष्णशब्दः वाक्यम् अथवा वाचकम् इत्यपि उच्यते। एवं वाक्यं, वाच्यं, वाचकं सर्वेपि शब्दाः सम्यक् ज्ञातव्याः, अन्यथा कन्फ्यूषन् भविष्यति अग्रे। कुतः वाक्यस्फोटसिद्धान्तः अग्रे मया वक्तव्यः। वाक्यं नाम किम् इति तदानीं प्रश्नः मास्तु, सर्वमुक्तवाक्यं नाम किम् इति न स्यात्। पदसमूहः वाक्यम् अथवा शब्दसमूहः वाक्यम् इति स्पष्टं भवेत्। इतः परम् अत्र वाच्यम् इति शब्दः निष्पन्नः खलु, तस्य शब्दस्य निष्पत्तिः कथं? वाक्यमिति इदानीम् अस्माभिः निष्पादितं, तत्र कुत्वं कृतं। वाच् नाम वच् धातोः ण्यत् प्रत्यये वृद्धौ कृतायां वाच् य इति स्थिते तत्र चकारस्य कुत्वं कृत्वा वाक्यम् इति निष्पादितं। चकारस्य कुत्वं भवति कस्मिन् पक्षे? यदा शब्दः उच्यते।